दशमस्कन्धः अथ षट्पञ्चाशत्तमोऽध्यायः 56th chapter from श्लोका 23. द्वन्द्वयुद्धं सुतुमुलम् उभयोर्विजिगीषतोः आयुधाश्वद्रुमैर्दोर्भिः क्रव्यार्ते श्येनयोरिव अष्टाविंशाहं वितरेतरमुष्टिभिः वज्रनिष्पेष परुषैः अविश्रममहर्निशम् मुष्टिविनिष्पात निष्पिष्टाङ्गोरुबन्धनः तत्त्वस्मिन्नगात्रः तमाहातीव विस्मितः त्वां सर्वभूतानां प्राणावोजस्सहो बलम् विष्णुं पुराणपुरुषं प्रभविश्वम् अधीश्वरम् विश्वसृजां सृष्टा सृज्यानामपि यच्च सत् कलयतानीश पर आत्मा तथात्मना केशद उत्कलित रोषकटाक्ष मोक्षैः वर्त्मादिशक्षुभित नक्रतिमिङ्गिलोब्धिः कृतस्वयश उज्ज्वलिता च लङ्का
रक्षस्यिरांसि दुविपेतुरिषुक्षतानि विज्ञात विज्ञानं वृक्षराजानमच्युतः राजहार महाराज भगवान् देवकी सुतः रविन्द्राक्षः पाणिना शङ्करेण तम् कृपया परया भक्तं प्रेम गम्भीरया गिरा तोरिह प्राप्त वयं वृक्षपते बिलम् नित्याभिशापं प्रमृजन्नात्मनो मणिना मुना स्वान्दुहितरं कन्या जाम्बवती मुदा परिहरणार्थं समणिना कृष्णायोपजहारः निर्गमं शौरे प्रविष्टस्य बिलं जनाः प्रतीक्ष्य द्वादशाः दुःखिता स्वपुरं ययुः देवकी देवी रुक्मिण्यानकदुन्दुभिः ज्ञातयो शोचन् बिलात् पृष्ठमनिर्गतम्
तं शपन्यस्ते दुःखिता द्वारकौकसः उपकृष्टुर्महामाया दुर्गां कृष्णोपलब्धये तु देव्युपस्थाना प्रत्यादिष्टाशिषा च बभूव सिद्धार्थः तदारो हर्षयन् हरिः उपलभ्य ऋषिकेशमृतं पुनरिवागतम् मणिग्रीवं सर्वे जातमहोत्सवाः समाहूय सभायां राजसन्निधौ किञ्च आख्याय भगवान् मणिं तस्मै न्यवेदयन् व्रीडितो रत्नं गृहीत्वा वामुखस्ततः प्यमानो भवनम् अगमत्वेन पाप्मना ध्यायन्त देवागं बलवद्विग्रहाकुलः मृजाम्यात्परज प्रसीदेत् अच्युतः कथम् कथं प्रजाज्ञात्मरज प्रसीदेत् वाच्युतः कथम् सोऽनुध्यायन्त देवागं बलवद्विग्रहाकुलः कथं प्रजाज्ञात्मरज प्रसीदेत् वाच्युतः कथम् कृत्वा साधु मह्यं स्यात् न शपेत्वा जनो यथा कृत्वा साधु मह्यं स्यात् न शपेत्वा
वेद्वाचनो यथा किं कृत्वा साधुमत्यं स्यात् न शयेद्वाचनो यथा दीर्घदर्शनं क्षुद्रं मूढं द्रविणलोलुपम् अदीर्घदर्शनं क्षुद्रं मूढं द्रविणलोलुपम् अदीर्घदर्शनं क्षुद्रं मूढं द्रविणलोलुपम् किं कृत्वा साधुमत्यं स्यात् न शयेद्वाचनो यथा अदीर्घदर्शनं क्षुद्रं मूढं द्रविणलोलुपम् दुहितरं तस्मै स्त्रीरत्नं रत्नमेव च दास्येतुवितरं तस्मै स्त्रीरत्नं रत्नमेव च दास्येतुवितरं तस्मै स्त्रीरत्नं रत्नमेव च उपायोऽयं समीचीनः तस्य शान्तिर्न चान्यथा उपायोऽयं समीचीनः तस्य शान्तिर्न चान्यथा उपायोऽयं समीचीनः तस्य शान्तिर्न चान्यथा दास्येतुवितरं तस्मै स्त्रीरत्नं रत्नमेव च उपायोऽयं समीचीनः तस्य शान्तिर्न चान्यथा एवं व्यवसितो बुद्ध्या तत्राजित्वसुतां शुभाम् एवं व्यवसितो बुद्ध्या तत्राजित्वसुतां शुभाम् एवं व्यवसितो बुद्ध्या तत्राजित्वसुतां शुभाम् स्वयमुद्यम्य कृष्णायोपजहारः स्वयमुद्यम्य कृष्णायोपजहारः मणिं च स्वयमुद्यम्य कृष्णायोपजहारः एवं व्यवसितो बुद्ध्या तत्राजित्वसुतां शुभाम् मणिं च स्वयमुद्यम्य कृष्णायोपजहारः सत्यभामां भगवानुपहेमे यथा विधि सत्यभामां भगवानुपयेमे यथा विधि तां सत्यभामां भगवानुपयेमे यथा विधि बहुवेयाचितां शीलरूपौदार्यगुणान्विताम् बहुभिर्याचितां शीलरूपौदार्यगुणान्वितां बहुभिर्याचितां शीलरूपौदार्यगुणान्वितां तां सत्यभामां भगवानुपयेमे यथा विधि बहुभिर्याचितां शीलरूपौदार्यगुणान्वितां नाहनमणिं प्रतीक्षामो वयं नृप भगवानाहनमणिं प्रतीक्षामो वयं नृपा भगवानाहनमणिं प्रतीक्षामो वयं नृपा भक्तान् देवभक्तस्य वयं च फलभागिनः आस्तां देवभक्तस्य वयं च फलभागिनः तवास्तां देवभक्तस्य वयं च फलभागिनः भगवानाहनमणिं प्रतीक्षामो वयं नृपा तवास्तां देवभक्तस्य वयं च फलभागिनः श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धेऽस्य मन्तकोपाख्याने षट्पञ्चाशत्तमोऽध्यायः उत्तरार्धे श्रीमन्तकोपाख्याने